नमो नमः सुप्रभातं सर्वेभ्यः कृते अद्य वयं कृते एकः विशेषदिनम् अस्माकं संस्कृतजीवने मम मित्रौ अपि अत्र स्तः किमपि वदतु सुहृत् यतीन्द्रः अद्य विषये अतीव सन्तुष्टदिवसं किमर्थम् इति वदति वयं भारतदेशं प्रति गत्वा किमपि ज्ञानं लब्धुं ज्ञानार्थाय एव गमिष्यामः। उत्तमं मम मित्रवर पुलुपिटि यतीन्द्रः भवान् अपि अद्य विषये किमपि वदतु। वक्तुं नास्ति। भवान् सन्तुष्टेन अस्ति किम्? सन्तुष्टेन अस्मि। अहमपि अद्य बहु सन्तुष्टेन अस्मि। किमर्थं वयम् अद्यावधि बहु प्रयत्नं कृतवन्तः संस्कृत सम्भाषणार्थाय इतोपि अभ्यसनार्थाय भारतं प्रति गन्तुम् अवस्थाः अभवत्। अतः इदानीं वयं सर्वेपि सज्जः स्मः। अतः गगनस्थानं प्रति गच्छन्तः समये सर्वेपि पुनर्मिलामः। तर्हि राम राम। बहु धन्यवादः सर्वेभ्यः कृते। निश्चयेन भारतदेशे मिलिष्यामः। निश्चयेन तथा कुर्मः सर्वेपि। भवन्तः अपि अपेक्षया तिष्ठन्तु इति निवर्तनं च करोमि। बहु धन्यवादः।